अथ आलवन्दारस्तोत्रम्। स्वादयन्निह सर्वेषां त्रयन्तारथं सुदुर्ग्रहम् स्तोत्रयामास योगीन्द्रस्तं वन्दे यामुनावयम्। स्वादयन्निह सर्वेषां त्रयन्तारथं सुदुर्ग्रहम् स्तोत्रयामास योगीन्द्रस्तं वन्दे यामुनावयम्। नमो नमो यामुनाय यामुनाय नमो नमः। नमो नमो यामुनाय यामुनाय नमो नमः। नमो यामुनपादाब्ज रेणुभिः पावितात्मने विदिताखिलवेद्याय गुरवे विदितात्मने। नमो चिन्त्याद्भुताक्लिष्ट ज्ञानवैराग्यरासये नाथाय मुनये गाध भगवद्भक्तिसिन्धवे। तस्मै नमो मधुजिदाङ्घ्रिसरोजतत्त्व ज्ञानानुरागमहिमातिशयान्तसिम्ने नाथाय नाथमुनयेऽत्र परात्र चापि नित्यं यदीयचरणौ शरणं मदीयम्। भूयो नमो परिमिताच्युतभक्तितत्त्व ज्ञानामृताब्धिपरिवाहसुभैर्वचोभिः लोकेवतीर्णपरमार्थसमग्रभक्ति योगाय नाथमुनये यमिनां वराय। तत्त्वेन यस्चिदचिदीश्वर तत्स्वभाव भोगापवर्गतदुपाय गतिरुदारः सन्दर्शयन्निरमिमितपुराणरत्नम् तस्मै नमो मुनिवराय पराशराय। माता पिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामम् श्रीमातदङ्घ्रियुगलं प्रणमामि मूर्ध्ना। यन्मूर्ध्नि मे श्रुतिशिरात्सु च भाति यस्मिन् अस्मन्मनोरथपथः सकलः समेति स्तोष्यामि नः कुलधनं कुलदैवतं तत् पादारविन्दमरविन्दविलोचनस्य तत्त्वेन यस्य महिमार्णवशीकराणुः शक्यो न मातुमपि सर्वपितामहाद्यैः कर्तुं तदीयमहिमा स्तुतिमोद्यताय। मह्यं नमोऽस्तु कवये निरपात्रपाय यद्वाश्रमावधीयता मतिवाप्यसक्तः स्तौमेवमेव खलु तेऽपि सदा स्तुवन्तः वेदाश्चतुर्मुखमुखाश्च महार्णवान्तः
कोमाजतोरणुकुलाचलयोर्विशेषः किञ्चैषसाक्त्यतिशयेन नु तेऽनुकम्प्यः स्तोतापितु स्तुतिकृतेन परिश्रमेण तत्र श्रमास्तु सुलभो मम मन्दबुद्धे रीत्योद्यमोऽयमुचितो मम चाब्जनेत्र नावेक्षसे यदि ततो भुवनान्यमुने नालं प्रभो भवितुमेव कुतः प्रवृत्तिः एवं निसर्गसुहृदि त्वयि सर्वजन्तोः स्वामिन् चित्रमिदमाश्रितवत्सलत्वं स्वाभाविकानवधिकातिशये श्रितृत्वं नारायण त्वयि न मृष्यति वैदिकः कः ब्रह्मा शिवः शतमखा परमासुराणि तेऽपि यस्य महिमार्णवविप्रुषस्ते कः श्रीयः परमसत्त्वसमाश्रयः कः पुण्डरीकनयना पुरुषोत्तमः कः कस्यायुतायुतसतैककलांसकांसे विश्वं विचित्रचिदचित्प्रविभागवृत्तं वेदापहारगुरुपातकदैत्यपीडा द्यापद्विमोचनमहिष्ठफलप्रदानैः कोऽन्यः प्रजापशुपति परिपातिकस्य पादोदकेन शशिवत्स्वशिरोधृतेन कस्योदरे हरविरिञ्चिमुखः प्रपञ्चः को रक्षति मम जनिष्ठ च कस्य नावे क्रान्त्वा निगीर्य पुनरोद्गिरति त्वदन्यः कः केन चैष परवानिति शक्यशङ्कः त्वं शीलरूपचरितैः परमः प्रकृष्ट सत्त्वेन सात्विकतया प्रबलैः शास्त्रैः प्रख्यातदैव परमार्थविदां मतैश्च नैवासुरप्रकृतया प्रभवन्ति बोद्धुम् उल्लङ्घिता त्रिविधसीमसमातिसायि सम्भावनं तव परिव्रडिमा स्वभावम् मायाबलेन भवतापि निगृह्यमानम् पश्यन्ति केचिदनिशं त्वदनन्यभावः यदण्डमण्डान्तरगोचरं च यद् दशोत्तराण्यवर्णानि यानि च गुणः प्रधानं पुरुषः परं पदं परात् परं ब्रह्म च ते विभूतयः वसीवदान्यो गुणवानिर्जुःशुचिर् मृदुर्दयालुर्मधुरस्थिरः समः कृतिकृताज्ञस्त्वमसि स्वभावतः समस्तकल्याणगुणामृतो दधिः उपार्योपार्याब्जवोऽपि पुरुषान्
प्रकल्प्यते ये सतमेत्यनुक्रमात् गिरस्तुदेकैकगुणावदीप्सया सदा स्थितानोद्यमतोऽतिसेरते त्वदाश्रितानां जगदोद्भवस्थिते प्रणाश संसारविमोचनादयः भवन्ति लीलाविदयस्तवैदिकः स्वदीयगम्भीरमनोनुसारिणः नमो नमो वाङ्मनसातिभूमये नमो नमो वाङ्मनसैकभूमये नमो नमोऽनन्तमहाविभूतये नमो नमोऽनन्तदयैकसिन्धवे न धर्मनिष्ठोऽस्मि न चात्मवेदी न भक्तिमां स्तोच्चरणारविन्दे अकिञ्चनो नन्यगतिशरण्य त्वत्पादमूलं शरणं प्रपद्ये न निन्दितं कर्म तदस्ति लोके सहस्रशो यन्न मया व्यधायि सोऽहं विपाकावसरे मुकुन्द क्रन्दामि सम्प्रत्यगतिस्तवाग्रे निमज्जतोऽनन्तव वारणवान्तः चिराय मे कुलमिवासि लब्धः त्वयापि लब्धं भगवन्निदानीम् अनुत्तमं पात्रमिदं दयायाः अभूतपूर्वं मम भावि किं वा सर्वं सहे मे सहजां हि दुःखम् किन्तु त्वदग्रे शरणागतानां पराभवो नाथ न तेऽनुरूपः निरासकस्यापि न तावदुत्सहे महेशहातुं तव पादपङ्कजम् रुषा निरास्तोऽपि शिशुस्तनन्दयो न जातु मातुश्चरणौ जिहासति तवामृतस्यन्दिने पादपङ्कजे निवेशितात्मा कथमन्यदीक्षति स्थितेरविन्दे मकरन्दनिर्भरे मधुव्रतो नेक्षुरकं विवीक्ष्यते त्वदङ्घ्रिमोद्दिश्य कदापि केनचित् यथा तथा वापि सकृत् कृतोऽञ्जलिः तदैव मोष्णात्यशुभान्यशेषतः शुभानि पुष्णाति न जातु हीयते उदीर्णसंसारदवासु सूक्ष्मणिं क्षणेन निर्वाप्य पराञ्च निर्वृतिं प्रयच्छति तोच्चरणारुणाम्बुज द्वयानुरागामृतसिन्धुशीकरः विलासविक्रान्तपरावरालयं नमस्य दार्तिक्षपणे कृतक्षणं धनं मदीयं तव पादपङ्कजं
कदा नु साक्षात्करवाणी चक्षुषा कदा पुनः शङ्खरथाङ्गकल्पक ध्वजारविन्दाङ्कुशवज्रलाञ्छनम् त्रिविक्रमात्वच्चरणाम्बुजद्वयम् मदीयमूर्धानमलङ्करिष्यति विराजमानोज्ज्वलपीतवाससं स्मितातशिशूनसमामलच्छविं निमग्ननाभिं तनुमाध्यमुन्नतं विशालवक्षस्थलशोभिलक्षणम् चकासतं जाकिणकर्कशैशुभैर्चतुर्भिराजानुबिलम्बिभिर्भुजैः प्रियावतं सोत्पलकर्णभूषण श्लथालकाबन्धविमर्दशंसिभिः उदग्रपीनां सविलम्बिकुण्डला लकाबलिबन्धुरकम्बुकन्धरम् मुखश्रियान्यकृतपूर्णनिर्मला मृतां सुबिम्बाम्बुरुहोज्ज्वलश्रियम् प्रबोद्धमोग्धाम्बुजचारुलोचनं सविभ्रमाभ्रूलतमोज्ज्वलाधरम् शुचिस्मितं कोमलगण्डमुन्नसम् ललाटपर्यन्तविलम्बितालकम् स्फुरत्किरीटाङ्गदहारकण्ठिका मणीन्द्रकाञ्चीगुणनूपुरादिभिः रथाङ्गसङ्घासिगदाधनुर्वरैर्लसत्तुलस्य वनमालयोज्ज्वलम् चकर्तयस्य भवनं भुजान्तरं तव प्रियं धाम यदीयजन्मभुः जगत्समस्तं यदपाङ्गसंश्रयं यदर्थमम्भोधिरमन्थ्यवन्दि च स्वैश्वरूपेण सदानुभूतया व्यपूर्ववद्विस्मयमादधानया गुणेन रूपेण विलासचेष्टितैः सदा तवैवोचितया तव श्रिया तया सासीनमनन्तभोगिनी प्रकृष्टविज्ञानवलैकधामने फणामणिभ्रातमयोगमण्डल प्रकाशमानोदरदिव्यधामने निवासशय्यासनपादुकां सुको पधानवर्षतपवारणादिभिः शरीरवेदैस्तव शेषताङ्गतैर्यथोचितं शेष इतीरिते जनैः दासः सखा वाहनमासनं ध्वजो यस्ते वितानं व्यजनं त्रयीमयः उपस्थितं तेन पुरोगरुत्मता त्वदङ्घ्रिसम्मरदकिणाङ्कशोभिना त्वदीयभोक्तोञ्जितशेषभोजिना त्वया निशिष्टा
आत्मभरेण यद्यथा प्रियेण सेनापतिनान्यवेदितत् तथानुजानन्तमुदारवीक्षणैः हता किल क्लेशमलैः स्वभावतः सदानुकूल्यैकरसैस्तवोचितैः गृहीत तत्परिचारसाधनैर्निसेव्यमाणं सचिवैर्यथोचितम् अपूर्वनानारसभावनिर्भर प्रबोधयामुग्धविदग्धलीलया क्षणाणुवक्षिप्तपराधिकालया प्रहर्षयन्तं महिषीं महाभुजम् अचिन्त्य दिव्याद्भुतनेत्ययौवना स्वभावलावण्यमयामृतोदधिम् श्रियः श्रियं भक्तजनैकजीवितं समर्थमापत्सखमर्थिकल्पकम् भवन्तमेवानुचरन् निरन्तरं प्रशान्तनिःशेषमनोरथान्तरः कदाहमैकान्तिकनित्यकिङ्करः प्रहर्षयिष्यामि सनाथ जीवितः धिगशुचिमविनीतं निर्दयं मामलज्वं परमपुरुषयोऽहं योगिवर्याग्रगण्ये विधिशिवसनकादैर्ध्यातुमत्यन्तदूरं तव परिजनभावं कामये कामवृत्तः अपराधसहस्रभाजनं पतितं भीमभवार्णवोदरे अगतिं शरणागतं हरे कृपया केवलमात्मसात् कुरु अविवेकघनान्धदिङ्मुखे बहुधा सन्ततदुःखवर्षिणे भगवन् भवदुर्दिने पथा स्खलितं मामवलोकयाच्युत न मृषा परमार्थमेव मे शृणु विज्ञापनमेकमग्रत यदि मे न दयिष्यसे ततो दयनीयस्तव नाथ दुर्लभः तदहं त्वदृतेन नाथवान् मदृते त्वं दयनीयवान् न च विधिनिर्मितमेतदन्वयम् भगवन् पालय मास्मजीहपः वपुरादिषु योऽपि कोऽपि वा गुणदोषानि यथा तथा विदः तदहं तव पादपद्मयो रहमद्यैव मया समर्पिता मम नाथ यदस्त्योऽस्म्यहं सकलं तद्वितवैव माधव नियतस्वमिति प्रबोधति रथवा किं नु समर्पयामि ते अवबोधितवानि मां यथा मयि नित्यां भवदीयतां स्वयं कृपयैतदनन्यभोग्यतां भगवन् भक्तिमपि प्रयच्छ मे तव दास्य सुखैकसाङ्गिनां भवनेषोऽस्तुपि कीटजन्म मे इतरावसथेषु मास्मभूदपि मे जन्म चतुर्मुखात्मना
सकृत्वदाकारविलोकनाशया तृणे कृतानोत्तमभोक्तिमुक्तिभिः महात्मभिर्मामवलोक्यतां नय क्षणेऽपि ते यद्विरहोति दुःसह न देहं न प्राणान् न च सुखमशेषविलसितां न चात्मानं नान्या किमपि तव शेषत्वविभवात् बहिर्भूतां नाथ क्षणमपि सहेयातु सतधा विनाशं तत् सत्यं मधुमथनविज्ञापनमिदां दुरन्तस्यानादे रपरिहरणीयस्य महतो नेहेनाचारोहां नृपसुरशुभस्यास्पदमपि दया सिन्धो बन्धो निरवधिकवात्सल्यजलधे तव स्मारं स्मारं गुणगणमिति सामि गतभिः अनेच्छन्नापेवां यदि पुनरिति सन्निवरजः तमास्थन्ना सद्मास्तुतिवचनभङ्गिमरचयम् तथापि तं रूपां वचनमवलम्ब्यापि कृपया त्वमेवैवं भूतां धरणिधर मे शिक्षय मनः पिता त्वं माता त्वं दयिततनयस्त्वं प्रियसुहृत् त्वमेव त्वं मित्रं गुरुरसि गतिस्सासि जगतां त्वदीयस्त्वद्भृत्यस्तव परिजनस्त्वद्गतिरहं प्रपन्नश्चैवं सत्यहमपि तवैवास्मि वरः जने त्वाहं वंशे महति जगति ख्यातयशसां शुचीनां युक्तानां गुणपुरुषतस्त्वस्थितिविदां निसर्गादेव त्वच्चरणकमलैकान्तमनसा अधोदः पापात्मा शरणदनिमज्जामि तमसे अमर्यादाक्षुद्रश्चलमतिरसूया प्रसबभो कृतघ्नो दुर्माने स्मरपरवशो वञ्चनपरः निशंसः पापिष्ठः कथमहमितो दुःखजलधे रपारादुत्तीर्णस्तव परिचरेयं चरणयो रघुवर यदभूस्त्वां तादृशो वायसस्य प्रणत इति दयालुर्यच्च चैद्यस्य कृष्ण प्रतिभवमपराधुर्मुग्धसायोज्जदो भुर्पदकिमपदमागस्तस्य तेऽस्ति क्षमायः ननो प्रपन्ना सकृदेवनाथ तवाहमस्मीति च याचमानः तवानुकम्प्या स्मरतः प्रतिज्ञां मदेकवर्जं किमिदं व्रतं ते आकृतिमात्वच्चरणारविन्द प्रेम प्रकर्षावधिमात्मवन्तं पितामहं नाथ मुनिं विलोक्य प्रसीद मदवृत्तमचिन्तयित्वा यत्पदाम्बरुहध्यान विध्वस्तासे सकल्मषः
वस्तुतामुपयातोऽहं यामुनेयं नमामि तं यत्पदाम्बरुहध्याना विध्वस्तासे सकल्मषः वस्तुतामुपयातोऽहं यामुनेयं नमामि तं श्रीमते रामानुजाय नमः।